की दुनिया में एक और दवा अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजरात प्रवासे सोमनाथ मन्दिरे पूजनं विधातुं सिद्धः असौ। सहैव मन्दिरन्यासस्य उपवेशनगताम् अध्यक्षताम् अपि कुर्यात् प्रधानमन्त्री। उत्तराखण्डस्य चमोली जनपदे हिमस्खलनकारणात् आबद्धेषु 55 संख्याकेषु श्रमिकेषु 51 संख्याकानां जातं मोचनम्। यत्र 4 श्रमिकाणां मृत्युः अथ आहताः श्रमिकाः चिकित्सालये। अन्येषामपि अन्वेषणकार्यं जायमानं युद्धस्तरे। भारतस्य विविधक्षेत्रेषु जातं रमजान सम्बद्धस्य चन्द्रस्य दर्शनं। पवित्र रमजान मासस्य आरम्भेण सहैव रोजा इत्युपवासस्य प्रथमः दिवसः एषः। अन्ताराष्ट्रीयवार्तासु ब्रिटेन देशे सम्प्राप्तः यूक्रेन देशस्य राष्ट्रपतिः जेलेन्स्की इत्यसौ अद्य यूरोपवर्ति देशानां सम्मेलने भवेत् सम्मिलितः। यूक्रेन देशस्य ब्रिटेन देशेन सह प्रायः $3 मिते ऋणादाने जाता सहमतिः। अथ क्रीडावार्तासु चैम्पियन्स् ट्रॉफी इत्येतस्यां क्रिकेट् प्रतियोगितायां 25 वर्षेभ्यः परं स्पर्धेतां भारत न्यूजीलैंड दले अद्य यदपि दलं जयेत् तत् स्पर्धेत ऑस्ट्रेलिया दलविरुद्धम् उपान्त्यचक्रे। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी गुजरात राज्यस्य 3 दिवसीय प्रवासे अस्ति। असौ अद्य तत्र सोमनाथ मन्दिरं प्रति गच्छेत्, यत्र प्रधानमन्त्री प्रथम ज्योतिर्लिङ्गभूते भगवतः सोमनाथ मन्दिरे विशेष पूजनं सम्पादयेत्। प्रधानमन्त्रिणः प्रवासम् एतमालक्ष्य तत्रत्य नागरिकेषु विशेषोत्साहः अस्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य तन्त्रीय समुपवेशन माध्यमेन ह्यः कृषिः ग्रामीण समृद्धिः च इत्येतस्मिन् विषये अर्थसङ्कल्प प्रस्तुतेः पश्चात् सम्बोधनं विहितवान्। प्रधानमन्त्रिणा अत्र समुद्घुष्टं यदस्माभिः एतस्मिन् अर्थसङ्कल्पे पीएम धनधान्य कृषि योजना इत्येतस्य योजना विशेषस्य प्रख्यापनं विहितमस्ति, यदन्तर्गतं देशे शतसङ्ख्याकेषु अल्पकृष्योत्पादकेषु जनपदेषु विशेषावधानं प्रदत्तमस्ति इति। प्रधानमन्त्री भारत मण्डपम् इत्यत्र NXT कॉन्क्लेव इत्याख्ये सम्मेलने सहभागं विहितवान्। सम्मेलनम् एतत् सम्बोधयता तेन प्रतिपादितं यत् देशस्य स्वप्नाः नववेगेन प्रवर्धमानाः। अधुना भारतं जगति श्रमबलार्थमेव न प्रत्युत विश्वबलार्थम् अभिज्ञायमानमस्ति इति। प्रधानमन्त्रिणा उक्तं यत् भारते अनन्ताः सम्भावनाः राजन्ते इति। रशिया देशीयः प्रख्यातः अन्तरिक्षयात्री ओलेग आर्टेमयेव इत्येषः नवदिल्लीस्थे भारतमण्डपे आयोजिते NXT इत्याख्ये सम्मेलनविशेषे प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलितवान्। तेन प्रधानमन्त्रिणे मोदिने अन्ताराष्ट्रिये अन्तरिक्षस्थानके संयोजितौ भारत रशिया देशयोः ध्वजौ समर्पितौ। तावत् रशिया देशीय वैज्ञानिकेन प्रसिद्धेन कोन्स्टेन्टिन् त्स्योल्कोवस्की इत्येतेन लिखितं ऑन द मून इति शीर्षकान्वितं पुस्तकमपि प्रधानमन्त्रिणे नरेन्द्र मोदिने आर्टेमयेव इत्यसौ अभ्यर्पितवान्। प्रधानमन्त्रिणा मोदिना ओलेग आर्टेमयेव इत्येतं सम्मिल्य X इत्याख्ये सामाजिकान्तर्जालफलके लिखितं रशिया देशस्य प्रमुखम् अन्तरिक्षयात्रिणम् ओलेग आर्टेमयेव इत्येतं सम्मिल्य प्रसन्नता अनुभूता। असौ कतिपयाग्रवर्तिषु अभियानेषु सर्वतः अग्रत्वं भजमानः अस्ति। तदीयोपलब्धयः अनेक युवजनान् विज्ञानस्य अन्तरिक्षस्य च जगति अधिविश्वं चमत्कर्तुं प्रेरयिष्यन्ति इति।
उपराष्ट्रपतिः जगदीप धनखडवर्यः ह्यः मुम्बईनगरस्य केपीबी हिन्दुजा महाविद्यालयस्य 75-वर्षपूर्तिसमारोहे मुख्यातिथित्वेन सम्मिलितः। अत्र कार्यक्रमे उपराष्ट्रपतिः सनातनधर्मं भारतीयायाः संस्कृतेः शिक्षायाः च आधारत्वेन प्रत्यपादयत्। तेन उक्तं यत् सनातनधर्मे अनेक वैश्विकाह्वानानां समाधानमस्ति। तेन जगति भारतं सर्वाधिकाकाङ्क्षी राष्ट्रत्वेन निरूपितम्। उपराष्ट्रपतिः जगदीप धनखडवर्यः एतस्मिन्नेव क्रमे भारतीयं गौरवं पुनरपि प्राप्तुं जनान् समाहूतवान्। We must remain well grounded and rooted to Sanatan. And Sanatan has to be part of our culture, our education. Because Sanatan stands for inclusivity. Sanatan offers solutions to the most intractable problems the global challenges indicate. I therefore appreciate it. केंद्रीय गृहमंत्री अमित शाह मणिपुर सुरक्षा स्थितिमालक्ष्य उच्चस्तरीयं समीक्षोपवेशनं नवदिल्ल्यां ह्यः अनुष्ठितवान्। एतस्मिन् हि समीक्षोपवेशने एतस्य मासस्य 8 दिनाङ्कं यावत् मणिपुरस्य सर्वेषु मार्गेषु नागरिकाणां मुक्तयातायातसौविध्यं सुनिश्चययितुम् अमित शाहः सबलं विनिर्दिष्टवान्। तेन एतदपि उद्घुष्टं यत् मार्गावरोधकाः कठोरदण्डेन अन्विता भवेयुः इत्येतदपि सुनिश्चेयम् इति। नवदिल्ली स्थिते विज्ञानभवने 49 लेखा सेवा दिवसीये कार्यक्रमे वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या मुख्यातिथित्वेन प्रतिभागितां वहितवती। कार्यक्रमं सम्बोधयन्ती असौ तत्र अध्यन्तर्जालसम्बद्धायाः सार्वजनिकवित्तीयप्रबन्धनप्रणाल्याः सविचारं महत्त्वातिशयं निरूपितवती। निर्मला सीतारामन्वर्यया इह उक्तं यत् अस्मिन् सौविध्यविशेषे सौविध्यान्तराणि अपि संयोजयिष्यन्ते यतः निखिले अपि देशे आंकिकीकरणं प्रवृद्धं समृद्धं च भविष्यति इति। PFMS integrates 250 or over 250 external systems such as the GEM portal, the GSTN, Tax Information Network, the TIN 2.0, PM Kisan and many more such. So 250 external systems are integrated and it serves end to end. So that is how digitalization has spread itself for effectiveness. ह्यः गुजरातराज्यं सम्प्राप्तः रेलमन्त्री अश्विनी वैष्णवः अहमदाबाद रेलस्थानके पुनर्विकासकार्याणां निरीक्षणात् परं गुजरातस्य प्रथमद्रुततमरेलपरियोजनाविषये संसूचितवान्। असौ निरूपितवान् यत् अहमदाबाद मुम्बई द्रुततमरेलपरियोजनानुगुणं 60-300 किलोमीटर मितदौर्यस्य सम्बद्धं कार्यजातं सम्पूरितमस्ति, यत्र प्रायः समुद्रान्तः 2 किलोमीटर मितं दूरं यावत् सुरङ्गनिर्माणमपि जातमस्ति। उत्तराखण्डस्य चमोली जनपदे हिमस्खलनकारणात् आबद्धेषु 55 संख्याकेषु श्रमिकेषु 51 संख्याकानां मोचनं जातं, यत्र 4 श्रमिकाणां मृत्युः संसूच्यते। अथ ये आहताः तेषां चिकित्सकीयोपचारः जायमानः। तावद् युद्धस्तरे मोचनप्रक्रिया एषा जायमाना एव इति ध्यातव्यम्। दिल्ल्यां सम्प्रति 15 वर्षेभ्यः अधिकपुरातनानि वाहनानि एप्रिल् मासस्य प्रथमदिनाङ्कतः शिलातैलादिकं न अवाप्तुमर्हेयुः। दिल्ल्याः एतादृशवाहनानां निष्कासनमपि जायेत। वस्तुतः प्रदूषणविरुद्धं दिल्ली प्रशासनं महत्त्वपूर्णं निर्णयमेतं विहितवत्। दिल्लीगतां प्रदूषणसमस्याम् अङ्गीकृत्य पर्यावरणमन्त्री मनजिन्दर सिंह सिरसा इत्यसौ सम्बद्धैः अधिकारिभिः सह समीक्षोपवेशनं ह्यः अनुष्ठितवान्। दिल्ल्याः उपराज्यपालः विनयकुमार सक्सेना इत्यसौ नवदिल्ल्यां पुष्पोत्सवस्य उद्घाटनं विहितवान्। नवदिल्लीस्थे सेण्ट्रल् पार्क इत्यत्र दिल्ल्याः उपराज्यपालेन वस्तुतः दिवसद्वयीयः पुष्पोत्सवः समुद्घाटितः। तेन एतस्मिन् समारोहे उक्तं यत् गत सार्ध-2 दिल्ल्याम् अद्भुतपरिवर्तनानि आयातानि सन्ति। एतस्यामेव शृङ्खलायां पर्यावरण तद्गत सौन्दर्यानुगुणं हि मार्गेषु पल्लवितानि विकसितानि च मनोहारीणि पुष्पदलानि दृश्यन्ते इति।
तदनुसारेण दिल्ली पुष्पस्थली जायेत इत्येवं यः स्वप्नः अस्माभिः दृष्टः आसीत् तस्य प्रपूरणे नागरिकाणामपि विशेषयोगदानमस्ति। तेन प्रधानमन्त्रिणः नरेन्द्रमोदिनः वचनं पुरस्कृत्य दिल्लीस्थाः जनाः सर्वे स्मारिताः यत् दिल्ली इतोपि सुन्दरी प्रकृत्या संयुता च सति पुष्पस्थली जायेत नाम इत्येतदर्थं प्रयत्नः विधेयः। भारतस्य विविधक्षेत्रेषु रमजानसम्बद्धस्य चन्द्रस्य दर्शनं जातमस्ति। भारते पवित्र रमजानमासस्य आरम्भेण सहैव रोजा इत्युपवासस्य प्रथमः दिवसः एषः। यद्यपि सऊदी अरबादिषु देशेषु ह्यः प्रभृति एव रमजानमासस्य आरम्भः जातः इत्यपि अवधातव्यम्। संयुक्तराज्य अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य अथ यूक्रेन देशस्य राष्ट्रपतेः जेलेन्स्की इत्येतस्य च मध्ये जातः विचारविनिमयक्रमिकः कटुसंवादः निखिलमपि विश्वं चिन्ताकुलं विहितवत्। वस्तुतः रशिया यूक्रेन देशयोः मध्ये जायमानायां संघर्षस्थित्यां गतवर्षत्रयतः यूक्रेन देशसम्बद्धं हितचिन्तनं कुर्वन्तः विश्वस्य पश्चिमवर्ती देशाः पुनरपि जेलेन्स्की इत्येतम् उद्दिश्य स्वसमर्थनं प्रकटितवन्तः। अथ असौ आश्वस्तीकृतः यत् संयुक्तराज्य अमेरिकीय नेतृत्वपरिवर्तने सति सम्बद्धनीतिपरिवर्तनकाले अपि यूरोपमहाद्वीपीयाः देशाः यूक्रेन देशसम्बद्धमेव हितचिन्तनं साधयेयुः इति। अत एव फ्रांस, ब्रिटेन, पोलैंड, स्पेन, आयरलैंड, आइसलैंड, जर्मनी, लिथुआनिया, मोल्डोवा, स्वीडन इत्येतान् देशान् समेत्य अन्यैः अपि बहुभिः देशैः स्वसमर्थनपरं वक्तव्यं बहुधा प्रत्यक्षतः अप्रत्यक्षतः अपि सम्प्रकाशितम्। बहुधा ट्रम्प समर्थने तत्परा इत्येवं मन्यमाना इटली देशस्य प्रधानमन्त्रिपदासीना मेलोनी इत्येषा अपि यूक्रेन देशस्य रक्षायै स्वप्रतिबद्धतां प्रदर्शितवती इति विशेषः। तावत् ऑस्ट्रेलिया, कैनेडा देशाभ्यां सह यूक्रेन देशस्य नागरिकाः अपि राष्ट्रपतेः जेलेन्स्की इत्येतस्य प्रबलसमर्थने समक्षमायाताः। चैम्पियन्स् ट्रॉफी इत्येतस्यां क्रिकेट प्रतियोगितायां 25 वर्षेभ्यः परं भारत न्यूजीलैंड दले स्पर्धेताम्। अद्य यदपि दलं जयेत् तत् ऑस्ट्रेलिया दलविरुद्धम् उपान्त्यचक्रे स्पर्धेत इति विशेषः। संस्कृतप्रियाः प्रियाः वीक्षकाः, साक्षात् संस्कृतसम्बद्धस्य साप्ताहिकस्य वार्तावली इत्याख्यकार्यक्रमस्य ह्यः प्रसारितं गतः 82-अधिक-400तमः अङ्कः अद्य पूर्वतः विनिर्धारिते समये नाम 7:30 पुनः प्रसार्येत। अङ्कमेतं भवन्तः अस्मदीयवाहिन्यां द्रष्टुं शक्नुवन्ति। तावत् पश्यन्तु लघुप्रचारचलच्चित्रम् एतत्। तावत् एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।